नमो नमः। मणिका संस्कृत अभ्यास पुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं सप्तदशम् अभ्यासं पठामः। अस्मिन् अभ्यासे तुमुन् प्रत्ययं पठामः। अधुना कतिचन वाक्यानि पश्यामः। बालकः स्नातुं स्नानालयं गच्छति। राहुलः पुस्तकं क्रेतुं आपणं चलति। बालिका कथां श्रोतुं मन्दिरं प्रविशति। रामः कार्यं कर्तुं कार्यालयं गच्छति। अत्र रेखाङ्कितपदानि कानि सन्ति? स्नातुं क्रेतुं श्रोतुं कर्तुं इति पदानि रेखाङ्कितानि सन्ति। स्नातुं स्ना इति धातुः तुमुन् इति प्रत्ययः। क्रेतुं क्री इति धातुः तुमुन् इति प्रत्ययः। श्रोतुं श्रु इति धातुः तुमुन् इति प्रत्ययः। कर्तुं कृ इति धातुः तुमुन् इति प्रत्ययः। पश्यन्तु, अत्र सर्वत्र तुम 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 इति श्रूयते। एतानि तुमुन्नन्तपदानि इति उच्यन्ते। अर्थात् एतेषाम् अन्ते तुमुन् प्रत्ययः वर्तते। येषां शब्दानाम् अन्ते तुमुन् प्रत्ययः भवति सः तुमुन्नन्तः शब्दः। सावधानतया पश्यन्तु, धातोः अनन्तरं तुमुन् प्रत्ययः युज्यते। यथा अत्र ज्ञा धातुः अस्ति। अत्र तुमुन् प्रत्ययस्य योजनेन ज्ञातुम् इति भवति। एवमेव पा धातोः तुमुन् प्रत्ययस्य योजनेन पातुम् इति भवति। दा धातोः तुमुन् प्रत्ययस्य योजनेन दातुम् इति भवति। सावधानेन पश्यन्तु, कर्तुं जेतुं पातुम् इत्यादीनि तुमुन् प्रत्यययुक्तानि पदानि सन्ति। यद्यपि तुमुन् इति प्रत्ययः, तथापि कर्तुं जेतुं पातुम् इत्यादिषु केवलं तुम तुम इति ध्वनिः श्रूयते। अर्थात् प्रयोगेषु तुम इत्येव भवति, उन् इत्यंशः न भवति। तुमुन् प्रत्ययः उद्देश्यार्थे प्रयोजनार्थे च भवति। अर्थात् तुमुन् प्रत्यययुक्तः शब्दः उद्देश्यम् अथवा प्रयोजनं सूचयति। यथा छात्रः पठितुं पाठशालां गच्छति। पठितुं पठनम् उद्देश्यम् इत्यर्थः। बालिका भोक्तुं पाकं करोति। भोक्तुं भोजनम् उद्देश्यम् इत्यर्थः। कस्मिन्नर्थे तुमुन् प्रत्ययस्य प्रयोगं कुर्मः वयम् इति विषयं पठामः। प्रथमं वाक्यं, बालकः स्नातुं स्नानालयं गच्छति। एतदेव वाक्यम् एवमपि भवति, बालकः स्नानाय स्नानालयं गच्छति। अत्र किं कृतम् अस्माभिः? स्नातुम् इति पूर्ववाक्ये वर्तते, तदेव स्नानाय इति परिवर्तनं कृतम्। बालकः स्नान करने के लिए स्नानालय जाता है। द्वितीयं वाक्यं किम्? बालकः खादितुं भोजनालयं गच्छति। एतद् वाक्यम् एवमपि लेखितुं शक्यते, बालकः खादनाय भोजनालयं गच्छति। पूर्ववाक्ये खादितुं वर्तते, अस्मिन् वाक्ये खादनाय इति वर्तते। अन्यत् सर्वमपि समानम्। अर्थात् चतुर्थी विभक्तेः यः अर्थः भवति सः एव अर्थः तुमुन्नन्तस्य अपि भवति। बालकः खाने के लिए भोजनालय जाता है। तृतीयं वाक्यं, बालिका
क्रीडितुं क्रीडांगणं गच्छति। पूर्वोक्तवदेव अत्र अपि बालिका क्रीडनाय क्रीडांगणं गच्छति। बालिका खेलने के लिए मैदान जाती है। चतुर्थं वाक्यं माता पक्तुं पाकशालां प्रविशति। माता पचनाय पाकशालां प्रविशति। माँ पकाने के लिए पाकशाला में प्रवेश करती है। अनेन तुमुन प्रत्ययः चतुर्थी विभक्तेः अर्थं बोधयति इति अवगतम्। अधुना तुमुन प्रत्ययः अन्यत्र कुत्र भवति इति पठामः। शक इश ज्ञा धातवः एतैः सह तुमुन्नन्तस्य प्रयोगः भवति। अधुना एतानि वाक्यानि पश्यन्तु। गौरी गानं गातुं शक्नोति। अत्र पश्यन्तु शक इति धातु योगे तुमुन् प्रत्ययः वर्तते। गातुं इति तुमुन्नन्तं पदं, गा इति धातुः, तुमुन् इति प्रत्ययः। गोविन्दः पठितुं शक्नोति। अत्र शक्नोति इति वर्तते, अतः पठितुम् इति तुमुन् अन्तस्य प्रयोगः भवति। पठ इति धातुः तुमुन् इति प्रत्ययः। बालकः शीतलपानीयं पातुम् इच्छति। अत्र इष् धातुयोगे तुमुन् प्रत्ययः वर्तते। इच्छति इति इष् धातोः वर्तमानकाले प्रथमपुरुष एकवचनम्। तस्य योगे तुमुन् प्रत्ययः। पातुम् इति तुमुन्नन्तं पदम्। पा इति धातुः तुमुन् इति प्रत्ययः। अहं देहल्यां वस्तुम् इच्छामि। वस्तुम् अर्थात् रहने के लिए। अत्रापि तथैव इच्छामि इति इष् धातुरूपं वर्तते। तस्य योगे तुमुन् प्रत्ययः। वस् इति धातुः तुमुन् इति प्रत्ययः। वस्तुम् इति तुमुन्नन्तं पदम्। लक्ष्मी कथां वक्तुं जानाति। अत्र जानाति इति ज्ञाधातुरूपयोगे तुमुन् प्रत्ययः वर्तते। वक्तुम् इति तुमुन्नन्तं पदम्। वच् इति धातुः, तस्मात् तुमुन् प्रत्ययः वक्तुम् इति। शक् इष् ज्ञा इत्यादीनां धातूनां प्रयोगे तुमुन् प्रत्ययान्तस्य प्रयोगः भवति इति अस्माभिः पठितम्। एतानि तुमुन्नन्तपदानि पश्यता। पठितुं, खादितुं, लेखितुं, क्रीडितुं, भोक्तुं, पक्तुं, द्रष्टुं, वक्तुं। किमत्र लक्षितम् अस्माभिः? यदा पठितुं, खादितुं, लेखितुं, क्रीडितुम् इत्यादीनि पठामः तदा इतुम् इतुम् इति ध्वनिः श्रूयते। यदा भोक्तुं, पक्तुं, द्रष्टुं, वक्तुम् इत्यादीनि पठामः तदा केवलं तुम् इति च ध्वनिः श्रूयते। अत्र ध्यातव्यः अंशः एतदस्ति यत् केषाञ्चन धातूनां तुमुन् प्रत्यययुक्तपदेषु मध्ये इ भवति, केषाञ्चन धातूनां न भवति इति। स्पष्टं खलु? अधुना अधोलिखितेषु वाक्येषु ये तुमुन् प्रत्ययान्ताः शब्दाः सन्ति तेषाम् अर्थं ज्ञात्वा प्रश्ननिर्माणं कुर्मः। अत्र प्रथमं वाक्यं वर्तते, अहं प्रधानमन्त्रिणः भाषणं श्रोतुं रक्तदुर्गं गच्छामि। अस्य अर्थः एवं वर्तते, अहं प्रधानमन्त्रिणः भाषणस्य श्रवणाय रक्तदुर्गं गच्छामि इति। अस्य प्रश्नः कथं कर्तव्यः इति जानन्ति? त्वं किं कर्तुं रक्तदुर्गं गच्छसि इति भवति। द्वितीयं वाक्यं वर्तते, मालाकारः
पुष्पाणि चेतुम् उद्यानं गच्छति। अस्य अर्थः मालाकारः पुष्पचयनाय उद्यानं गच्छति इति। अस्य प्रश्नः एवं भवति, मालाकारः किं कर्तुम् उद्यानं गच्छति। तृतीयं वाक्यम्, अर्जुनः योद्धुम् उद्यतः अस्ति। अर्जुनः युद्धाय उद्यतः अस्ति इति अस्यार्थः। प्रश्नः कथं भवेदिति जानन्ति वा? अर्जुनः किं कर्तुम् उद्यतः अस्ति? चतुर्थं वाक्यं, त्वं पुराणं पठितुम् इच्छसि। अस्य प्रश्नः एवं, तथैव त्वं किं कर्तुम् इच्छसि? पञ्चमं वाक्यं, जनकः गंगायां स्नातुं हरिद्वारम् अगच्छत्। जनकः किं कर्तुं हरिद्वारम् अगच्छत् इति अस्य प्रश्नः भवति। अधुना तुमुन्नन्तस्य प्रयोगे प्रश्नः कथं कर्तव्यः इत्यंशः ज्ञातः किल? अधुना अधोलिखितेषु पदेषु युक्तं पदं विचिन्त्य रिक्तस्थानानि पूरयामः। रिक्तस्थानानि पूरयितुम् अत्र कतिचन शब्दाः दत्ताः, ते च खादितुं, क्रेतुं, गन्तुं, दातुं, कर्तुम्। एतानि तुमुन्नन्तानि पदानि। अधुना एतेषाम् अर्थान् पश्यामः। खादितुं खादनाय, क्रेतुं क्रयणाय, गन्तुं गमनाय, दातुं दानाय, कर्तुं करणाय। अधुना रिक्तस्थानानि पूरयामः। छात्राः जन्तुशालां पंक्तिबद्धाः तिष्ठन्ति। अत्र रिक्तस्थाने किं पदं भवति? खादितुमिति भवति वा, क्रेतुमिति वा, गन्तुमिति वा, दातुमिति वा, कर्तुमिति भवति वा इति वदन्तु। पश्यन्तु, जन्तुशालां खादितुं पंक्तिबद्धाः भवन्ति वा? किमर्थं पंक्तिबद्धाः भवन्ति? गमनार्थं पंक्तिबद्धाः भवन्ति। छात्राः जन्तुशालां गन्तुं पंक्तिबद्धाः तिष्ठन्ति। दानशीलाः वस्त्राणि आगच्छन्ति। अत्र किं पदं भवति रिक्तस्थाने? दानशीलाः वस्त्राणि किं कर्तुम् आगच्छन्ति? आम्, दातुम् आगच्छन्ति। दानशीलाः वस्त्राणि दातुम् आगच्छन्ति। सभायां शान्तिव्यवस्थाम् आरक्षकाः सन्ति। अधुना दत्तपदेषु कानि अवशिष्टानि सन्ति? खादितुं, क्रेतुं, कर्तुम् इति। अधुना अस्मिन् किं पदं भवति? कर्तुम् इति पदं भवति। सभायां शान्तिव्यवस्थां कर्तुम् आरक्षकाः सन्ति। पुस्तकप्रदर्शन्यां जनाः पुस्तकानि आगच्छन्ति। पुस्तकप्रदर्शन्यां जनाः पुस्तकानि किं कर्तुम् आगच्छन्ति? खादितुम् आगच्छन्ति वा, क्रेतुम् आगच्छन्ति वा? आम्, क्रेतुम् आगच्छन्ति। पुस्तकप्रदर्शन्यां जनाः पुस्तकानि क्रेतुम् आगच्छन्ति। मेलापके परिवारसदस्याः मिष्टान्नम् उपविशन्ति। मेलापके परिवारसदस्याः मिष्टान्नं खादितुम् उपविशन्ति। अवगतम् अधुना? मेलापके परिवारसदस्याः मिष्टान्नं खादितुम् उपविशन्ति। अत्र वाक्यद्वयं वर्तते। तत्र पूर्वक्रियापदेन तुमुन् इति संयोज्य संयुक्तं वाक्यं लिखामः। प्रथमं वाक्यद्वयं वर्तते। सुलेखा आपणं गच्छति, सा यानम् आरोहति। अत्र पूर्वक्रियापदं किं? गच्छति इति। धातुः गम् इति। तस्य तुमुन् प्रत्यये किं भवति? गन्तुम् इति भवति। द्वितीयवाक्ये विद्यमानः सा इति शब्दः न भवति। अधुना
तुमुन् प्रत्ययम् उपयुज्य वाक्यद्वयस्य संयोगेन एकं संयुक्तं वाक्यं कुर्मः। सुलेखा आपणं गन्तुं यानं आरोहति इति भवति। द्वितीयं वाक्यद्वयं वर्तते, माता आम्रं कृन्तति, सा छुरिकाम् आनयति। अस्मिन् वाक्ये पूर्वक्रियापदं कृन्तति इति, धातुः कृत् इति। तस्य तुमुन् प्रत्यये किं रूपं भवति? कर्तितुम् इति भवति। अत्र द्वितीये वाक्ये विद्यमानः सा इति शब्दः न भवति। अधुना संयुक्तं वाक्यं एवं भवति, माता आम्रं कर्तितुं छुरिकाम् आनयति। तृतीयं वाक्यद्वयं वर्तते, पंकजः गुरुं प्रदर्शयति, सः लेखं लिखति। अत्र वाक्ये पूर्वक्रियापदं वर्तते प्रदर्शयति इति, प्रदर्शयितुम् इति अस्य तुमुन्नन्तं रूपम्। द्वितीयवाक्ये विद्यमानः सः इति शब्दः न भवति। अधुना संयुक्तं वाक्यं भवति, पंकजः गुरुं प्रदर्शयितुं लेखं लिखति। चतुर्थं वर्तते, कन्या दीपं प्रज्वालयति, सा दीपशलाकाम् आनयति। अधुना भवन्तः वदन्तु, अस्य कथम् एकवाक्ये निर्माणं भवति इति। प्रथमं सोपानं किम्? अत्र वाक्यद्वयं वर्तते, तत्र प्रथमक्रियापदं किमिति द्रष्टव्यम्। एवं खलु, वाक्यद्वये प्रज्वालयति आनयति इति क्रियापदद्वयं वर्तते। सत्यं, तत्र पूर्वतनक्रियापदं किम्? आम्, प्रज्वालयति इति। द्वितीयवाक्ये विद्यमानस्य सा इत्यस्य स्वीकारः न भवति। एवम् अधुना संयुक्तं वाक्यं कथं भवति वदन्तु। कन्या दीपं प्रज्वालयितुं दीपशलाकाम् आनयति इति। एवं साधु उक्तं भवद्भिः। वाक्यद्वयस्य वाक्यैकनिर्माणे किं करणीयमिति ज्ञातम्? प्रथमतया वाक्यद्वये पूर्वं विद्यमानं क्रियापदं किमिति द्रष्टव्या। तस्य तुमुन्नन्तरूपं लेखनीयं भवति। अनन्तरं यदा संयुक्तं वाक्यं कुर्मः, तदा द्वितीयवाक्ये विद्यमानानां सा, सः, तत् इत्यादीनि सर्वनामानि त्यक्तव्यानि। इत्यंशद्वयं ज्ञातव्यम्। अधुना एतानि तुमुन्नन्तपदानि सावधानेन पश्यन्तु। नी, नेतुं, जी, जेतुं, क्री, क्रेतुं। सावधानेन पश्यन्तु, यदि धातोः अन्ते इकारः अथवा ईकारः वर्तते तर्हि तस्य तुमुन्नन्तपदे एकारो भवति। अत्र नी धातोः अन्ते ईकारः वर्तते, अतः तस्य तुमुन्नन्तपदं नेतुम् इति भवति। स्तु स्तोतुं, श्रु श्रोतुं। यदि धातोः अन्ते उकारः अथवा ऊकारः भवति तर्हि तस्य ओकारो भवति। यथा अत्र स्तु इत्यत्र अन्ते उकारः वर्तते, अतः तस्य तुमुन्नन्तपदं स्तोतुम् इति भवति। स्मृ स्मर्तुं, भृ भर्तुं। यदि धातोः अन्ते ऋकारः भवति तर्हि तस्य अर् इति परिवर्तनं भवति। यथा स्मृ इत्यत्र धातोः अन्ते ऋकारः वर्तते, अतः तस्य तुमुन्नन्तरूपे अर् इति भवति, स्मर्तुम् इति। तुमुन् प्रत्ययान्तं पदम् अव्ययं भवति, अतः तेभ्यः विभक्तिप्रत्ययाः न भवन्ति। कतिचन तुमुन्नन्तरूपाणि पठामः। पा,
पा तुम पा तुम चल चल ई तुम चली तुम शी शी ई तुम शेई तुम पच पच तुम पक तुम भिद भिद तुम भेद तुम पृच पृच तुम प्रष्टुम लभ लभ तुम लब्धुम स्मृ स्मृ तुम स्मर्तुम गा तुम गातुम हस इ तुम हसितुम बुध इ तुम बोधितुम शुद्ध इ तुम शोधितुम वह तुम वोढुम सह तुम सोढुम। एतावता भवद्भिः पठिताः अंशाः। तुमुन इति एकः प्रत्ययः, सः धातुना सह युज्यते। येषामन्ते तुमुन वर्तते तानि पदानि तुमुन्नन्तपदानि इति कथ्यन्ते, यथा गन्तुम् इत्यादीनि। प्रयोगेषु तुम इत्येव भवति, उन इत्यंशः न भवति। तुमुन् प्रत्ययः चतुर्थी विभक्तेः अर्थं बोधयति। सः रात्रौ भोजनाय गच्छति। सः रात्रौ भोक्तुं गच्छति। केषाञ्चन धातूनां तुमुन् प्रत्यये परे मध्ये इ भवति, केषाञ्चन धातूनां न भवति इति। यथा पठ इ तुम पठितुम गा तुम गातुम इति। वाक्यद्वयस्य संयुक्त वाक्यनिर्माणे किं करणीयम् इति च ज्ञातम्। तुमुन् प्रत्ययान्तम् अव्ययम् भवति, अतः तेभ्यः विभक्तिप्रत्ययाः न भवन्ति। तुमुन् प्रत्ययः इश् शक् ज्ञा धातूनां योगे अपि भवति। एषा चलनचित्रं द्रष्टुम् इच्छति। धातोः अन्ते इकारः अथवा ईकारः वर्तते चेत् तस्य तुमुन् प्रत्यये परे एकारो भवति। जी तुम जेतुम। धातोः अन्ते उकारः अथवा ऊकारः भवति चेत् तस्य ओकारो भवति। श्रु तुम श्रोतुम। धातोः अन्ते ऋकारः भवति तर्हि तस्य अर् इति भवति। भ्रु तुम भर्तुम। एतावता अस्माभिः मणिका अभ्यासपुस्तकस्य सप्तदशे अभ्यासे तुमुन् प्रत्ययः इति विषयः पठितः। अग्रिमभागे पुनः मिलामः। धन्यवादः।